ॐ नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। संस्कृत शास्त्र संस्कृति भारतीय संस्कृतेः उद्धारकान् स्वामी चरणान् सश्रद्धं नमस्कृत्य अद्यतनं व्याख्यानं प्रारभ्यते। इतः पूर्वं वर्णात्कारः इत्यस्य अर्थविषये अस्माभिः चर्चा कृता आसीत्। तत्र सिद्धांत दिशा अर्थः न जातः आसीत्, मध्ये दोषः आसीत् तच्छब्दे। तत्र दोष परिहाराय अस्माभिः यत्नः विधातव्यः वर्तते। अथ च अत्र ये खलु विद्वांसः सन्ति, उत्तम घोष महोदयाः एवं राहुल मायती महोदयाः, अभिजीत महोदयाः, तेषां कश्चन प्रश्नः अपि अवशिष्टः आसीत्। तस्मिन् दिने नेटवर्क समस्या कारणात् प्रश्नः न सम्यक्तया श्रोतुं शक्यते स्म। अतः एते विद्वांसः संप्रार्थ्यन्ते यत् ते स्वकीयं प्रश्नं वदन्तु। नहि रक्षति डुक्रीयकरणे एतावदेव मया श्रुतं, तत्र कः प्रश्नः इति नावगतं। पुनश्च मया यदा उत्तरं दातुम् आरब्धं तदानीं कनेक्टिविटी नाभवत्। अतः राहुल महोदयाः उत्तरं श्रुतवन्तः, किन्तु अन्ये विद्वांसः न श्रुतवन्तः। अतः सर्वेपि विद्वांसः विचारेण लाभान्विताः स्युः इति धिया विद्वांसः प्रार्थ्यन्ते यत् वदन्तु कः प्रश्नः आसीत् इति। तदनन्तरम् अद्यतनं पाठं प्रारभिष्ये। महोदय, तत्र संशयनिवारणं जातमस्ति, यतोहि तत्र डुक्रीकरण इत्यनेन व्याकरणस्य ग्रहणमिति पूर्वं चिन्तितमासीत्, परन्तु तत्तु नास्ति। डुक्रीकरण इत्यनेन केवलं पाठस्य एव ग्रहणं, तन्नाम व्याकरणस्य एवं तथा पाठेन लाभः नास्ति, तस्य सम्यक् ज्ञानेन एव मोक्षः लभ्यते, केवलं तत् पाठमात्रेण लभ्यते इति। अतः तत्र संशयः सत्यम्। अधुना संपूर्णं पद्यं स्मरन्ति? संपूर्णम् उत्तम घोष महोदयाः? आमां, संपूर्णं पद्यं तत्र तु पूर्वभागः कः अस्ति इति न ज्ञायते, परन्तु उत्तरार्धं वदन्तु। भजगोविन्दं गोविन्दं भज मूढमते, तत् सम्प्राप्ते सन्निहिते काले नहि रक्षति डुक्रीकरणे इति आसीत् खलु। सम्प्राप्ते सन्निहिते काले नहि रक्षति डुक्रीयकरणे भज गोविन्दं मूढमते इति। एवं खलु? आमां, स्मर्यते? आमां, एतादृशः एव भावः अस्ति। सम्प्राप्ते काले अधुना पश्यन्तु। अधुना नहि रक्षति डुक्रीयकरणे, तस्मात् गोविन्दं भज कम् उद्दिश्य? मूढमतिम् उद्दिश्य इदं पद्यं भगवत्पादैः उक्तम्। भज गोविन्दं मूढमते, हे मूढमते गोविन्दं भज।
प्राप्ते सन्निहिते काले नहि नहि रक्षति डुक्रिय करणे। डुक्रिय करणे भवतां रक्षा न करिष्यति, अतः हे मूढ़मते गोविंदं भज। तर्हि अधुना ये प्रत्युत्पन्नमतयः सन्ति, विद्वांसः सन्ति, तेषां कृते भजनं न अपेक्षते। यतोहि शब्द अपि ब्रह्म एव वर्तते। शब्दोपासना इत्युक्ते ब्रह्मोपासना। भगवत्पादस्य इदं वचनम् अधमाधिकारिणां कृते वर्तते। अधुना गोविन्दस्य भजनेन शास्त्रे प्रवृत्तिः, शास्त्र प्रवृत्तौ सत्याम् अंतःकरणस्य शुद्धता, तदनन्तरं तत्त्वमसि इत्यादि वाक्यजन्य ज्ञानं, तेन ज्ञानेन च ब्रह्मणः प्राप्तिः। तर्हि ये प्रत्युत्पन्नमतयः सन्ति, विद्वांसः सन्ति, विशिष्टधीमन्तः सन्ति, तेषां कृते तु शास्त्रमेव शरणम्। अन्यथा केवलं गोविंद भजनेन एव मोक्ष प्राप्ति स्यात्। तर्हि श्रुति विरोधः अथ च शास्त्र विरोधापत्तिः। एक विज्ञानेन सर्व विज्ञानम्, ऋते ज्ञानान्न मुक्तिः, ज्ञानम् अतिरिच्य मुक्तेः मोक्षस्य साधनं किमपि न भवति। तर्हि अधुना गोविंद भजनेनापि अन्तो गत्वा ज्ञानमेव प्राप्तव्यम्। यतो हि श्रुतौ ऋते ज्ञानान्न मुक्तिः नान्यः पंथा विद्यते अयनाय इत्युक्तम् अस्ति। अन्यः पंथा न विद्यते। ज्ञानातिरिक्तेन अन्येन केनचित् साधनेन ब्रह्मणः प्राप्तिः भवितुं नार्हति। अतः ज्ञानैक प्राप्यं ब्रह्म वर्तते। ज्ञानातिरिक्तेन अन्येन केनचित् साधनेन प्राप्यं नास्ति। तर्हि अधुना इह जन्मनि ये उत्तमाधिकारिणः वर्तन्ते, विद्वांसः सन्ति, ते तत्त्वज्ञानेन ब्रह्म प्राप्तुं शक्नुवन्ति। किन्तु ये अधमाधिकारिणः सन्ति, तेषां तत्त्वज्ञानं शास्त्राध्ययनाभावात् तत्त्वज्ञानं भवितुं नार्हति। तर्हि तेषां कृते कः उपायः? भगवान् शंकराचार्यः परम कारुणिकः। अतः उत्तमाधिकारिणां कृते शास्त्रं शरणं वर्तते, मध्यमाधिकारिणां कृते गुरुवाक्यं शास्त्रं च शरणं वर्तते। किन्तु ये अधमाधिकारिणः सन्ति, अधुना तेषाम् उद्धारः कथं स्यात् इति विचिन्त्य तैः गोविंद भजनं, श्रीकृष्ण भजनं सम्पादनीयम्। तेन अग्रजन्मनि इह जन्मन्येव वा शास्त्रे प्रवृत्ति स्यात्। शास्त्र प्रवृत्तौ सत्यां शास्त्राध्ययनेन
अंतःकरणस्य सिद्धतायां सत्यां तेषां तत्त्वमसि इत्यादि वाक्यजन्यं ज्ञानं स्यात् तेन ज्ञानेन ब्रह्म साक्षात्कारः भवितुमर्हति इति धिया भगवत्पादैः भज गोविन्दं मूढमते इत्युक्तम्। अन्यथा मूढमति शब्दस्य तस्मिन् पद्ये स्वारस्यं किमस्ति? भज गोविन्दं प्रत्युत्पन्नमते इति तु नोक्तम्। प्रत्युत्पन्नमतीनां कृते तु शास्त्रमेव वर्तते, मननम् अस्ति, निदिध्यासनं वर्तते। आत्मा वारे द्रष्टव्यः, श्रोतव्यः, मन्तव्यः, निदिध्यासितव्यः इति श्रुतिवचनं वर्तते। अतः प्रत्युत्पन्नमतीनां कृते तु निदिध्यासनादिकं विहितम् अस्ति। अतः यदा अस्याः ब्रह्मविद्यायाः अधिकारी कः इति आकांक्षा जाता, तदानीं वेदान्तसारे भवन्तः स्मरन्तः स्युः। अस्याः ब्रह्मविद्यायाः अधिकारी कः? तर्हि किमुक्तं? विधिवदधीत वेद वेदांगत्वेन पाततोऽधिगताखिल वेदार्थोऽस्मिन् जन्मनि जन्मान्तरे वा काम्य निषिद्ध वर्जन पुरस्सरम नित्य नैमित्तिक प्राश्चित्तोपासनानुष्ठानेन निर्गत निखिल कल्मषतया नितान्त निर्मल स्वान्तः साधन चतुष्टय संपन्नः प्रमाता। तर्हि विधिवदधीत वेद वेदांगत्वेन पाततो धिगताखिल वेदार्थः अस्मिन् जन्मनि जन्मान्तरे वा। तर्हि अधुना वेद वेदांगानाम् अर्थज्ञानेनैव अंतःकरणस्य नितान्त निर्मल स्वान्तःकरणः यदा मनुष्यः भवति तदा एव स अस्याः वेदांत विद्यायाः अधिकारी। अतः साधन चतुष्टय संपन्नः भवति तदा एव। तर्हि साधन चतुष्टय संपन्नता अंतःकरणस्य निर्मलता शास्त्र ज्ञानेनैव स्यात्। तर्हि अधुना शास्त्र ज्ञानस्यैव नहि नहि रक्षति दुःखीकरणे इत्यत्र शास्त्राध्ययनस्यैव यदि निषेधः स्यात् अनेन वाक्येन, तर्हि वेदांत विद्यायाः यः अधिकारी उक्तः अधुना अधिकारी लक्षणे साधन चतुष्टय संपन्नता अंतःकरणस्य निर्मलता इत्यादिकं सन्निविष्टं वर्तते। अधुना तेन साकमस्य विरोधः आपद्येत। यतोहि वेद ज्ञानमपि वेदांग ज्ञानमपि न अपेक्षते। वेदांगम् इत्युक्ते व्याकरणम्। अधुना नहि नहि रक्षति डुक्रीकरणे डुक्रीयकरणे इति व्याकरणस्य उपलक्षणं स्यात्। तर्हि अधुना वेदांगं नहि रक्षति। वेद ब्रह्म साक्षात्कारे वेदांगम् उपयोगी न भवति, अयमर्थः लभ्येत। तर्हि अधुना वेदांगाध्ययनस्य व्याकरणस्यैव निषेधः अनेन वाक्येन अन्तो गत्वा प्राप्तः इति कृत्वा तेन समम् अस्य भगवत्पादवचनस्य विरोधः स्यात्। अतः तथा अर्थः वर्णनीयः, येन विरोधः न स्यात्। स च अर्थः कः? तर्हि शब्दपारायण मात्रेण अर्थज्ञानरहित शब्दपारायणेन अदृष्टं अभ्युदयः नैव सिद्ध्यति। अपितु भाष्येपि भगवता भाष्यकृता किमुक्तं? शब्द प्रयोगे धर्मः ज्ञाने वा धर्मः इति उपक्रम्य प्रक्रिया ज्ञान पूर्वक शब्द प्रयोगे धर्मः अयमेव सिद्धान्तः पस्पसायां भगवता भाष्यकृता प्रतिपादितः। अतः केवलं ज्ञानेपि धर्मः नास्ति, प्रयोगेपि धर्मः नास्ति, अपितु ज्ञानपूर्वक शब्द प्रयोगे धर्मः। यदा वयं
ज्ञात्वा रामः इति शब्दः प्रयुज्यते तदा एव अनेन साधु शब्द प्रयोगेन अदृष्टम् उत्पद्यते, पुण्यम् उत्पद्यते। केवलं ये प्रक्रियाम् अज्ञात्वा प्रक्रियाम् अजानन्तः शब्द प्रयोगं कुर्वन्ति तेषां कृते तु धर्मः नैव वर्तते। ये जानन्ति, प्रक्रियामपि जानन्ति, किन्तु शब्द प्रयोगं, साधु शब्द प्रयोगं न कुर्वन्ति तेषां कृतेपि ज्ञानं नोत्पद्यते। अतः ज्ञानपूर्वक शब्द प्रयोगे एव धर्मः। अवगतम्? आम् आम् महोदय, अवगतम्। तर्हि अद्यतनं व्याख्यानं प्रारभ्यते। सर्वे प्रायः आगताः स्युः। तत्र तच्छब्दे दोषः आसीत्, यतोहि तच्छब्दः अपि वर्णत्व व्याप्य जात्यवच्छिन्नस्य बोधकः अस्ति इति कृत्वा तच्छब्दे दोषः आगतः। तस्य दोषस्य वारणाय पुनः परिष्कारः क्रियते। वर्णत्व व्याप्य जाति विशिष्टात् कार प्रत्ययः, वर्णत्व व्याप्य जाति विशिष्टात् कार प्रत्ययः। अधुना जाति वैशिष्ट्यम् उभय संबंधेन विवक्षितम्। प्रथमः संबंधः स्वावच्छिन्न बोधकत्वेन तात्पर्य विषयत्व, द्वितीयः संबंधः स्वविशिष्ट शक्ति पर्याप्त्यधिकरणत्व इत्युभय संबंधेन। वर्णत्व व्याप्य जाति विशिष्टात् कार प्रत्ययः, जाति वैशिष्ट्यञ्च स्वावच्छिन्न बोधकत्वेन तात्पर्य विषयत्व, स्वविशिष्ट शक्ति पर्याप्त्यधिकरणत्व इत्युभय संबंधेन। अधुना द्वितीय संबंधे शक्ति वैशिष्ट्यमपि वर्तते। तर्हि संबंध घटक शक्ति वैशिष्ट्यञ्च स्वावच्छिन्न निरूपितत्व, स्वेतर धर्मावच्छिन्ना निरूपितत्व इत्युभय संबंधेन। अधुना पश्यन्तु, एकत्र पूर्वं समन्वयं कुर्मः। वर्णत्व व्याप्य जाति विशिष्टः यः भविष्यति तस्मात् कार प्रत्ययः भविष्यति। तर्हि अकारः इत्यत्र कार प्रत्ययः इष्यते। अतः वर्णत्व व्याप्य जाति वैशिष्ट्यम् अशब्दे वक्तव्यम्। तदा एव अशब्दात् कार प्रत्ययस्य साधुत्वं प्रतिपादयितुं शक्यते। अधुना वर्णत्व व्याप्या जातिः अत्वरूपा जातिः, अत्व जातिः वर्णत्व व्याप्या जातिः भवति। अतः वर्णत्व व्याप्या जाति अत्वरूपा जाति, तस्याः जातेः वैशिष्ट्यम् अशब्दे बोधनीयम्। प्रथम संबंधः अस्ति स्वावच्छिन्न बोधकत्वेन तात्पर्य विषयत्व। स्वपदेन वर्णत्व व्याप्य जाति गृह्यते। प्रकृतस्थले वर्णत्व व्याप्य जातिः वर्तते अत्वरूपा जाति। एवञ्च स्वावच्छिन्न बोधकत्वेन तात्पर्य विषयत्व इत्युक्ते अत्वावच्छिन्न बोधकत्वेन तात्पर्य विषयत्व। तर्हि अशब्दः अत्वावच्छिन्नं बोधयतु कारकं वक्तुस्तात्पर्यं वर्तते। अशब्दः अत्वावच्छिन्नं बोधयतु इत्याकारकं वक्तुस्तात्पर्यं वर्तते। अतः स्वावच्छिन्न बोधकत्वेन तात्पर्य विषयत्व अशब्दे समागतम् इति प्रथम संबंधेन अत्व वैशिष्ट्यम् अशब्दे समागतम्। द्वितीयः संबंधः वर्तते स्वविशिष्ट शक्ति पर्याप्त्यधिकरणत्व इति द्वितीयः संबंधः। स्वपदेन अत्रापि अत्वरूपा जातिः ग्राह्या। तद्वैशिष्ट्यं शक्तौ वक्तव्यम्। अशब्दनिष्ठायां शक्तौ अत्वजाति वैशिष्ट्यं वक्तव्यम्। उभाभ्यां संबंधाभ्यां
प्रथमः सम्बन्धः वर्तते स्वावच्छिन्न निरूपितत्व, तर्हि स्वम् अत्वरूपा जातिः, तदवच्छिन्नः तन्निरूपितत्व अशब्दनिष्ठायां शक्तौ वर्तते। कथम्? अधुना पश्यन्तु। अर्थनिरूपिता शक्तिः शब्दे तिष्ठति। अर्थनिरूपिता शक्तिः शब्दे तिष्ठति। यथा घटत्वावच्छिन्नार्थनिरूपिता शक्तिः कस्मिन् पदे वर्तते? घटपदे। पटत्वावच्छिन्नार्थनिरूपिता शक्तिः कुत्र अस्ति? पटे अस्ति महोदय। पटे वर्तते। साधु। मठत्वावच्छिन्नार्थनिरूपिता शक्ति मठे वर्तते। तर्हि शक्तौ अर्थनिरूपितत्वं भवति। शक्ति पदनिष्ठा शक्ति अर्थनिरूपिता भवति। तर्हि अत्र अशब्दस्य अर्थः अ इ उण् इत्यत्र पठितस्य अशब्दस्य अर्थः अकारः। तर्हि अर्थः वर्तते अकारः। तर्हि अर्थनिरूपितत्वं किन्निष्ठायां शक्तौ वर्तते? अशब्दनिष्ठायां शक्तौ अरूपार्थनिरूपितत्वम् अस्ति। अतः स्वावच्छिन्न निरूपितत्वं, स्वम् इत्युक्ते अत्वं, स्वावच्छिन्नः तदर्थ निरूपितत्वं अ इ उण इत्यत्र पठित अशब्दनिष्ठायां शक्तौ वर्तते। अतः स्वावच्छिन्न निरूपितत्व संबंधेन अरूपार्थ निरूपितत्वम् अरूपार्थ निरूपितत्वस्य अशब्दनिष्ठायां शक्तौ सत्वात् अत्व जाति वैशिष्ट्यम् अकारनिष्ठायाम् अशब्दनिष्ठायां शक्तौ समागतम्। द्वितीयः संबंधः वर्तते स्वेतर धर्मावच्छिन्ना निरूपितत्व। तर्हि स्वम् अत्वं स्वेतर धर्मः घटत्वादिकं तदवच्छिन्नः घटादिः तद अनिरूपितत्वं तद अनिरूपितत्वमपि वर्तते घट शब्दे। यतो हि शब्दस्य यः अर्थः भवति तादृशार्थ निरूपिता शक्ति एव शब्दे तिष्ठति। तर्हि पश्यन्तु, शब्दे इत्युक्ते अकारे एका शक्तिः वर्तते। तस्याः शक्तेः नाम अस्ति एक्स। अकारे एका शक्तिः वर्तते, तस्याः शक्तेः नाम वर्तते एक्स। तर्हि अशब्दनिष्ठा एक्स शक्ति अशब्दस्य यः अर्थः तेन अर्थेन निरूपिता वर्तते। तर्हि एवं मन्यताम् अशब्दस्य अर्थः अस्ति वायि। तर्हि वायि निरूपिता शक्तिः कुत्र अस्ति? अशब्दे। वायि निरूपितत्वं कुत्र अस्ति? राहुल जी? अशब्दे। अधुना अर्थ निरूपितत्वं शक्तौ वक्तव्यम्। अर्थ निरूपिता शक्तिः भवति, पदं न। अर्थ निरूपिता शक्तिः भवति। तर्हि एवं मन्यताम् अशब्दे या शक्ति वर्तते तस्याः शक्तेः नाम अस्ति एक्स। अशब्दस्य यः अर्थः वर्तते स अर्थः वायि अस्ति। तर्हि वायि निरूपितत्वं कुत्र वर्तते? इत्यस्य अर्थे।
घटस्थले अहं समन्वयं कृत्वा दर्शयामि। घटपदे या शक्तिः वर्तते सा शक्ति अस्ति ए नामिका, तस्याः शक्तेः नाम अस्ति ए। घट शब्दस्य यः अर्थः अस्ति सः अर्थः अस्ति बी, तर्हि अर्थनिरूपितत्वं शक्तौ वर्तते भवति इति नियमः। तर्हि घट शब्द निष्ठा या शक्तिः वर्तते सा शक्ति का ए, तर्हि तस्यां शक्तौ अर्थनिरूपितत्वं वक्तव्यं। तर्हि घट शब्दस्य अर्थः वर्तते बी, तर्हि बी निरूपितत्वम् अस्ति ए इत्यत्र। घटे घट शब्दे या शक्तिः वर्तते तस्याः शक्तेः नाम किम्? ए। तर्हि बी निरूपितत्वं कुत्र अस्ति, कुत्र आगतम्? ए मध्ये आगतम्। ए मध्ये आगतम्। अवगतं सम्यक्तया राहुल जी? हाँ अवगतम, लेकिन फिर से एक बार बोल दीजिए, ठीक समझ में नहीं आ रहा है क्या कहना क्या चाहते हो, मतलब क्यों कह रहे हैं ये सब? यतोहि शक्ति द्वितीय संबंधे, पहले इसको समझिए, अर्थ निरूपितत्वं शक्तौ भवति। शक्ति पदनिष्ठा शक्ति अर्थ निरूपिता भवति। इदम् अवगतम्? हाँ पदनिष्ठा शक्ति किं निरूपिता भवति? अर्थ निरूपिता भवति। वदतु। पदनिष्ठा शक्तिः अर्थ निरूपिता भवति। पदनिष्ठा शक्ति अर्थ निरूपिता भवति। हाँ हाँ पुनः वदतु। पदनिष्ठा शक्तिः अर्थ निरूपिता भवति। पदनिष्ठा शक्तिः अर्थ निरूपिता भवति। तर्हि अर्थ निरूपितत्वं कुत्र गच्छति? शक्तौ महोदय। पदनिष्ठ शक्तौ। हाँ हाँ साधु साधु। या निरूपिता अस्ति तस्यामेव निरूपितत्वं भविष्यति। अर्थ निरूपिता शक्तिः अस्ति, तर्हि अर्थ निरूपितत्वं शक्तौ भविष्यति। एतद् अवगतम्? आम् महोदय। तर्हि यस्य पदस्य यः अर्थः तादृशार्थ निरूपितत्वमेव तत्पदनिष्ठ शक्तौ भविष्यति। यथा घट शब्दस्य अर्थः अस्ति कम्बुग्रीवादि मत्पदार्थः, तर्हि कम्बुग्रीवादि मत्पदार्थ निरूपितत्वं घटपदनिष्ठ शक्तौ भविष्यति। घटपदस्य यः अर्थः न वर्तते, यथा पटः घट शब्दस्य अर्थः नास्ति, मठः घट शब्दस्य अर्थः नास्ति, तर्हि पटार्थ निरूपितत्वं घटपदनिष्ठ शक्तौ नास्ति। मठार्थ निरूपितत्वं घटपदनिष्ठ शक्तौ नास्ति। एतद् अवगतं न वा? आम् महोदय। आम् महोदय। अधुना यः द्वितीयः सम्बन्धः वर्तते, वर्णात्कारः इत्यस्य यः अर्थः कृतः, तत्र यः द्वितीयः सम्बन्धः अस्ति स वर्तते स्वविशिष्ट शक्ति पर्याप्त्यधिकरणत्व। अयं द्वितीयः सम्बन्धः। तर्हि स्वपदेन वर्णत्व व्याप्य जातिः ग्राह्या तद्वैशिष्ट्यं शक्तौ वक्तव्यम्। तर्हि केन सम्बन्धेन? तर्हि स्वावच्छिन्न निरूपितत्व स्वेतर धर्मावच्छिन्ना निरूपितत्व स्वेतर धर्मावच्छिन्न अनिरूपितत्व इत्युभय सम्बन्धेन। यथा अ इत्यत्र यः अत्वरूपः धर्मः अस्ति, जातिस्वरूपः धर्मः, तद्वैशिष्ट्यं
अशब्दनिष्ठ शक्तौ वक्तव्यम्। केन केन संबंधेन? उभय संबंधेन। स्वावच्छिन्न निरूपितत्व। तर्हि स्वम् अशब्दस्य अर्थः कः अस्ति? अशब्दस्य अर्थः अ, इ शब्दस्य अर्थः इ, उ शब्दस्य अर्थः उ। तर्हि अशब्दस्य अर्थः कः वर्तते? एव। राहुल जी, तर्हि स अर्थ इत्युक्ते वाच्यः। वाच्यता केन धर्मेण अवच्छिन्ना वर्तते? उत्तम जी। आम् महोदय, उत्तम जी। अत्वधर्मावच्छिन्न। हाँ, अत्व। तर्हि अत्र स्वपदेन अत्वधर्मः गृह्यते। तर्हि अत्वावच्छिन्नः भवति अ, इत्वावच्छिन्नः भवति इ, घटत्वावच्छिन्नः भवति घटः। तर्हि अत्वावच्छिन्नः अ, अयमेव अर्थः वर्तते। तन्निरूपितत्वं अशब्दनिष्ठ शक्तौ अस्ति न वा? अस्ति महोदय। अस्ति। तर्हि स्वावच्छिन्न निरूपितत्व संबंधेन अत्वजाति वैशिष्ट्यम् अशब्दनिष्ठ शक्तौ समागतम्। प्रथमः संबंधः समागतः। द्वितीयः संबंधः वर्तते स्वेतर धर्मावच्छिन्न अनिरूपितत्व। तर्हि अत्र स्वपदेन पुनः अत्वं ग्राह्यं। स्वेतर धर्मः भवति घटत्वं, तदवच्छिन्नः घटः। तादृश घटरूपार्थ निरूपितत्वं कुत्र अस्ति, कुत्र नास्ति? उत्तम जी, घटरूपार्थ निरूपितत्वं किं पदनिष्ठ शक्तौ अस्ति, किं पदनिष्ठ शक्तौ नास्ति? घटपदनिष्ठ शक्तौ वर्तते। साधु साधु साधु। घटपदनिष्ठ शक्तौ घटार्थ निरूपितत्वम् अस्ति, किन्तु अपदनिष्ठ शक्तौ घटार्थ निरूपितत्वं नास्ति। अतः अनिरूपितत्वम् आगतं न वा? स्वेतर धर्मावच्छिन्न अनिरूपितत्वम् अपदनिष्ठ शक्तौ समागतम्। अतः अपदनिष्ठा या शक्ति सा अत्वजात्या स्वावच्छिन्न निरूपितत्व स्वेतर धर्मावच्छिन्ना निरूपितत्व इत्युभय संबंधेन विशिष्टा जाता। तस्याः शक्तेः पर्याप्त्यधिकरणम्। पर्याप्त्यधिकरणम् इत्युक्ते पर्याप्ति संबंधेन अधिकरणम्। अपदम् अस्ति न वा? अस्ति। अरूपार्थ निरूपिता या शक्तिः अस्ति सा शक्तिः पर्याप्ति संबंधेन अशब्दे तिष्ठति। अतः अपदनिष्ठा शक्तेः पर्याप्ति संबंधेन अधिकरणम् अपदमेव जातम्। तर्हि अत्र स्वावच्छिन्न बोधकत्वेन तात्पर्य विषयत्व स्वविशिष्ट शक्ति पर्याप्ति अधिकरणत्व इत्युभय संबंधेन वर्णत्व व्याप्य जाति वैशिष्ट्यम् अशब्दे समागतम्। अतः अशब्दात् कार प्रत्ययः भविष्यति। अधुना तच्छब्दात् कार प्रत्ययस्य आपत्तिः न वर्तते, यतोहि तच्छब्दे प्रथमः संबंधः वर्तते। प्रथमः संबंधः इत्युक्ते वर्णत्व व्याप्य जात्यवच्छिन्न बोधकत्वेन तात्पर्य विषयत्व। अकारं वदामि तं शृणु इत्यत्र यः तच्छब्दः वर्तते स अत्वावच्छिन्न बोध तात्पर्येन उच्चरितम् अस्ति। यतोहि मदुच्चरितः तच्छब्दः अत्वावच्छिन्नं बोधयतु इत्याकारकं वक्तुस्तात्पर्यं वर्तते इति कृत्वा अत्वावच्छिन्न बोध तात्पर्येन उच्चरितत्वस्य तच्छब्दे सत्वात् स्वावच्छिन्न बोधकत्वेन तात्पर्य विषयत्वं तच्छब्दे अस्ति इति कृत्वा प्रथम संबंधेन वर्णत्व व्याप्य जाति वैशिष्ट्यं तच्छब्दे समागतम्।
किन्तु द्वितीयः सम्बन्धः नास्ति। द्वितीयः सम्बन्धः स्वविशिष्टशक्तिपर्याप्त्यधिकरणत्वं नास्ति। यतोहि स्वपदेन अत्र वर्णत्व व्याप्य जातिः ग्राह्या। प्रकृतस्थले वर्णत्व व्याप्य जातिः अस्ति अत्वरूपा जातिः। तदवच्छिन्नः अ तदर्थ निरूपितत्वं तच्छब्दनिष्ठ शक्तौ अस्ति। किन्तु द्वितीय संबंध घटक वैशिष्ट्य नियामकः यः द्वितीयः संबंधः नास्ति। स्वेतर धर्मावच्छिन्ना निरूपितत्व स्वं भवति अत्वं स्वेतर धर्मः घटत्वं तदवच्छिन्नः घटः तन्निरूपितत्वम् अपि तच्छब्दनिष्ठायां शक्तः वर्तते। यतोहि तच्छब्दः जगतः वर्तमानान् सर्वान् पदार्थान् बोधयति। तच्छब्दः जगति यावन्तः पदार्थाः सन्ति तान् सर्वान् अपि पदार्थान् तच्छब्दः बोधयति। एतादृशं किमपि वस्तु न वर्तते यद् वस्तु तच्छब्दः न बोधये। अधुना पश्यन्तु, एतादृशं किमपि वस्तु वर्तते यद् वस्तु तच्छब्दः बोधयितुं न समर्थः स्यादिति। तच्छब्दः घटमपि बोधयति, पटमपि बोधयति, मठमपि बोधयति, उत्तम महोदयमपि बोधयति, राहुल महोदयमपि बोधयति, सर्वं बोधयति। अतः तच्छब्दे सर्वार्थ निरूपिता शक्तिः वर्तते। तर्हि तच्छब्दनिष्ठायां शक्तौ यथा अत्वावच्छिन्नार्थ निरूपितत्वम् अस्ति तदवत् अत्वेतर घटत्वावच्छिन्नार्थ निरूपितत्वम् अस्ति न वा? अस्त्येव। यदि तच्छब्दस्य वाच्याः सर्वेऽपि पदार्थाः वर्तन्ते तर्हि सर्वार्थ निरूपितत्वं तच्छब्दनिष्ठायां शक्तौ अस्ति। तर्हि अत्वेतर घटत्व रूप धर्मावच्छिन्न निरूपितत्वमेव अस्ति, अनिरूपितत्वं न वर्तते इति कृत्वा एकसत्त्वेपि द्वयं नास्ति इति न्यायेन स्वावच्छिन्न निरूपितत्व संबंधेन अत्वरूप जाति वैशिष्ट्यस्य तच्छब्दनिष्ठायां शक्तौ सत्त्वेपि स्वेतर धर्मावच्छिन्ना निरूपितत्व संबंधेन अत्वरूप जाति वैशिष्ट्यस्य तच्छब्दनिष्ठायां शक्तौ अभावात् एकसत्त्वेपि द्वयं नास्ति इति नियमेन तच्छब्दनिष्ठा शक्तिः अत्वरूप जाति विशिष्टा न जाता। अतः तच्छब्दात् कार प्रत्ययस्य आपत्तिः न वर्तते इति तच्छब्दात् कार प्रत्ययस्य आपत्तिः वारिता। तदुपरि पूर्व पक्षी तर्हि इदानीं वर्णात्कारः इत्यस्य अर्थः कः जातः? एकवारं पुनः वदामि। वर्णत्व व्याप्य जाति विशिष्टात् कार प्रत्ययः जाति वैशिष्ट्यञ्च स्वावच्छिन्नबोधकत्वेन तात्पर्य विषयत्व स्वविशिष्ट शक्ति पर्याप्त्यधिकरणत्व इत्युभय संबंधेन द्वितीय संबंध घटक वैशिष्ट्यञ्च स्वावच्छिन्न निरूपितत्व स्वेतर धर्मावच्छिन्न अनिरूपितत्व इत्युभय संबंधेन अयं परिष्कृतः अर्थः सिद्धान्तिभिः प्रतिपादितः। तदुपरि पूर्व पक्षी वदति एतादृशार्थ स्वीक्रियते तर्हि अधुना असंभव रूपः दोषः असंभवापत्तिः। यतोहि अधुना अस्य परिष्कृतस्य अर्थस्य कः निष्कर्षः इति निष्कर्षं यदि भवन्तः जानन्ति चेत् कुत्र कार प्रत्ययः भविष्यति कुत्र न भविष्यति इति ज्ञातुं सौकर्यं स्यात्। यस्य शब्दस्य एक एव अर्थः वर्णरूपः अर्थः तस्मात् शब्दात् कार प्रत्ययः भविष्यति। यस्य शब्दस्य एकातिरिक्तः अर्थः वर्तते तस्मात्
शब्दात् कार प्रत्ययः न भविष्यति। अधुना पश्यन्तु, अ सिद्धान्ती किं कथयति, अशब्दस्य अ इ उण इत्यत्र पठितस्य अशब्दस्य एक एव अर्थः वर्तते, अरूपः अर्थः। अतः तदतिरिक्तः अर्थः नास्ति। अतः अशब्दात् कार प्रत्ययः भविष्यति अकारः। किन्तु यस्य शब्दस्य वर्णः अपि अर्थः वर्तते, वर्णातिरिक्तः अन्यः अपि अर्थः वर्तते, तस्मात् कार प्रत्ययः न भविष्यति। यथा तच्छब्दः, तच्छब्दस्य वर्णरूपः अर्थः अपि अस्ति, वर्णातिरिक्तः अपि अर्थः घटादिः वर्तते। अतः तच्छब्दः एकाधिकार्थबोधकः, अतः तच्छब्दात् कार प्रत्ययः न भविष्यति। अधुना परिष्कारस्य निष्कर्षः कः जातः राहुल जी? वर्णत्व व्याप्य जाति अधुना आचार्यः परिष्कारं न पृच्छामि, परिष्कारस्य निष्कर्षः जातः यस्य शब्दस्य एकः एव अर्थः भविष्यति वर्णरूपः, तस्मात् कार प्रत्ययः भविष्यति। यस्य शब्दस्य वर्णातिरिक्तः घटादिः अर्थः अस्ति, तस्मात् कार प्रत्ययः न भविष्यति। तत्र दृष्टान्तं पश्यन्तु, अ इ उण इत्यत्र पठितस्य अशब्दस्य एकः अर्थः अस्ति वर्णरूपः, तस्मात् कार प्रत्ययः भविष्यति। किन्तु तच्छब्दस्य अरूप वर्णातिरिक्तः घटादिरपि अर्थः वर्तते, अतः तच्छब्दः एकाधिकार्थबोधकः, अतः तस्मात् कार प्रत्ययः न भविष्यति। तर्हि निष्कर्षः कः आगतः? यस्य शब्दस्य एकः अर्थः स च वर्णरूपः, तस्मात् कार प्रत्ययः भविष्यति। यस्य शब्दस्य वर्णातिरिक्तः अर्थः अस्ति, तस्मात् कार प्रत्ययः न भविष्यति इति निष्कर्षः अस्य परिष्कृतस्य अर्थस्य आगतः। तर्हि एवं अवगतम्? लेकिन गुरुजी हाँ, अकारस्य तु वर्णः एव अर्थः अस्ति इति नास्ति, विष्णुवाचकः शब्दोऽपि अकारः इति श्रूयते। न अधुना तद्विषये चिन्ता मास्तु, अहं यदा वक्ष्यामि तदा प्रष्टव्यम्। अधुना सिद्धान्ती परिष्कारं कृतवान्, तर्हि तस्य परिष्कृतस्य अर्थस्य कः अर्थः जातः? अतएव मया असम्भवः इति उच्यते खलु। अतएव एतादृश परिष्कृतार्थस्वीकारे असम्भवः इति मया प्रतिपाद्यते एव। किन्तु असम्भव दोष प्रतिपादनात् पूर्वम् अस्य परिष्कृतस्य अर्थस्य तात्पर्यं किं जातमिति नूतनाः छात्राः यदि अवगच्छन्ति चेत् तेषां सौकर्यं भवति। आं सत्यं सत्यम्, अस्तु अस्तु। आं महोदय। तर्हि यस्य शब्दस्य पृच्छन्तु पृच्छन्तु। न महोदय, केवलम् एवं। तर्हि निष्कर्षः भवद्भिः अवगतः? आं महोदय, स्पष्टतया। राहुल जी, अधुना पूर्वपक्षी वदति एतादृशः परिष्कृतः अर्थः अङ्गीक्रियते चेत् असम्भवापत्तिः, असम्भवरूपः दोषः स्यात्। कदाचिदपि कस्माच्चिदपि शब्दात् कार प्रत्ययः न स्यात्। कथम्? तर्हि इदानीं राहुल महोदयानां मतम् उपस्थापयामि। अ इ उण इत्यत्र अकारः वर्णवाचकः वर्तते, किन्तु वर्णातिरिक्तं वासुदेवरूपम् अर्थमपि बोधयति, विष्णुरूपम् अर्थमपि बोधयति। अतः वर्णातिरिक्तः विष्णुरूपः अर्थः जातः। जातश्चेत् द्वितीय संबंधेन स्वविशिष्ट शक्ति पर्याप्त्यधिकरणत्व
अनेन संबंधेन अत्वजाति वैशिष्ट्यम् अपदनिष्ठायां शक्तौ न स्यात्। कथम्? अधुना स्वावच्छिन्न निरूपितत्वम् अस्ति, स्वम् अत्वं तदवच्छिन्न निरूपितत्वम् अशब्दनिष्ठायां शक्तौ वर्तते, किन्तु स्वेतर अत्वेतर धर्मः भवति वासुदेवत्वं विष्णुत्वं वा तदवच्छिन्नः भवति वासुदेवः विष्णुः, तदर्थ निरूपितत्वमपि अस्ति। अतः स्वेतर धर्मावच्छिन्ना निरूपितत्वम् अकारनिष्ठायां शक्तौ नागतम् इति कृत्वा तच्छब्दस्थले यथा स्वेतर धर्मावच्छिन्ना निरूपितत्व रूपस्य द्वितीय संबंध घटक वैशिष्ट्य नियामकस्य संबंधस्य अभावात् एकसत्त्वेपि द्वयन्नास्ति इति न्यायेन अत्वरूप जाति वैशिष्ट्यम् अकारनिष्ठायां शक्तौ नासीत् इति कृत्वा यथा तत्र कार प्रत्ययः न भवति स्म, तदानीम् अत्र इष्टस्थले अशब्दात् अपि कार प्रत्ययः न स्यात् इति एका अनुपपत्तिः। अधुना पश्यन्तु, सिद्धान्ती वदेत् अस्तु तथा अन्यत्र अशब्दस्य विष्णुः अर्थः इति अन्यत्र तथा स्वीकर्तुं शक्यते, किन्तु अत्र अ इ उण् इत्यत्र पठितस्य अशब्दस्य अयमेव अर्थः, तस्य विष्णुवाचकत्वम् अस्माभिः न स्वीक्रियते, अस्माकं तथा आग्रहः नास्ति। तर्हि तदुपरि पूर्वपक्ष वैयाकरणानामेव सिद्धान्तः वर्तते, रूपं शब्दस्य शब्दसंज्ञा, शब्दस्य स्वं रूपमपि संज्ञी, शब्दशास्त्रे या संज्ञा तां विना, अर्थात शब्दस्य आनुपूर्वी अपि अर्थः भवति, शब्दशास्त्रे या संज्ञा वर्तते तां विना। तर्हि अ शब्दशास्त्रीय संज्ञा अस्ति। राहुल जी, हाँ बोलिए। शब्दशास्त्रीय संज्ञा नास्ति। तर्हि अशब्दस्य आनुपूर्वी अपि अर्थः भविष्यति। तर्हि अधुना अशब्दस्य द्वौ अर्थौ आगतौ, एकः अरूपः, द्वितीयः अत्वरूपानुपूर्वी, द्वौ अर्थौ आगतौ न वा? आम् आगतम्। तर्हि अधुना अयम् अशब्दः अपि एकाधिकार्थबोधकः भवति न वा? हाँ भवति। तर्हि अधुना अशब्दात् कार प्रत्ययः न स्यात् इति तु अधुना इति तु जातम्। अधुना परिष्काररीत्या कथं न भवति? तर्हि वदामः, अत्वावच्छिन्नार्थ बोधनेच्छया अशब्दः उच्चरितः वर्तते इति कृत्वा स्वावच्छिन्न बोधकत्वेन तात्पर्य विषयत्वम् अशब्दे अस्ति, किन्तु स्वविशिष्ट शक्ति पर्याप्त्यधिकरणत्व रूपः द्वितीयः संबन्धः न वर्तते। कथम्? अत्र वैशिष्ट्य नियामकौ द्वौ संबन्धौ स्तः, स्वावच्छिन्न निरूपितत्व, स्वेतर धर्मावच्छिन्ना निरूपितत्व। तर्हि स्वम् अत्वं तदवच्छिन्नार्थ निरूपितत्वम् अकारनिष्ठायां शक्तौ वर्तते, किन्तु स्वेतर भवति अत्वत्वम्, तदवच्छिन्ना भवति अत्वरूपानुपूर्वी, तादृशानुपूर्वी रूपार्थ निरूपितत्वमपि अशब्दनिष्ठायां शक्तौ वर्तते, यतोहि शब्दशास्त्रीया या संज्ञा न वर्तते तादृशः शब्दः आनुपूर्विमपि बोधयति इति स्वं रूपं शब्दस्य शब्दसंज्ञा इति शास्त्रेण बोध्यते। तर्हि अशब्दस्य एवञ्च अत्वरूपानुपूर्वी इति इमौ द्वौ अर्थौ स्तः इति कृत्वा अत्र अशब्दादपि कार प्रत्ययः न स्यात्। एवमेव इ शब्दात्, उ शब्दात्, ह शब्दात् क्वचिदपि कार प्रत्ययः न स्यात्। तदुपरि सिद्धान्ती वदति यत् अस्तु
अधुना अशब्दस्य द्वौ अर्थौ स्तः, अरूपः अर्थः एवञ्च अत्वरूपानुपूर्विरूपः अर्थः। तर्हि उभयोः अर्थयोः अशब्दस्य भिन्ना भिन्ना शक्तिः अंगीक्रियते, एका शक्तिः नास्ति, भिन्ना भिन्ना शक्तिः अशब्दस्य अकार रूपे अर्थे आनुपूर्व्याञ्च स्वीक्रियते। तर्हि अधुना द्वे शक्ति स्तः, तर्हि अत्वरूपानुपूर्व्यर्थ निरूपिता शक्तिः या अशब्दे वर्तते, सा शक्तिः अरूपार्थ निरूपिता नास्ति। या अरूपार्थ निरूपिता शक्तिः वर्तते, सा शक्तिः अत्वरूपानुपूर्व्यर्थ निरूपिता नास्ति। अतः स्वेतर धर्मावच्छिन्ना निरूपितत्व अरूपार्थ निरूपितायाम अशब्दनिष्ठायाम शक्तौ आगमिष्यति, अतः न दोषः। तदुपरि पूर्वपक्षी वदति यत् भवद्भिः भिन्ना शक्तिः स्वीकर्तुं न शक्यते। कथं? यतोहि शब्दार्थयोर्मध्ये यदि भिन्ना भिन्ना शक्तिः अंगीक्रियेत तर्हि सकृद् उच्चरितः शब्दः सकृदेव अर्थं गमयति, न तु वारं वारम् इति नियमेन। सकृद् उच्चरितेन शब्देन कस्यचित् सकृदर्थस्यैव बोधः स्यात्। एवञ्च अशब्दस्य उच्चारणे सति कदाचित् अरूपार्थस्य कदाचित् अत्वरूपानुपूर्व्यर्थस्य च बोधः स्यात्। एककालावच्छेदेन अर्थस्य आनुपूर्व्याश्च बोधः न स्यात्। सिद्धान्ति भवति न स्यात् तर्हि न भवतु, कः दोषः? तर्हि उच्यते हरिकारिका विरोधः। यतोहि वाक्यपदीये न सोऽस्ति प्रत्ययो लोके यः शब्दानुगमादृते अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते। लोके एतादृशं किमपि सविकल्पकं ज्ञानं नास्ति यस्मिन् ज्ञाने शब्दः न भासते। घटः इत्युच्यमाने घट इत्यस्मात् शब्दात् जायमाने ज्ञाने यथा घटत्वावच्छिन्नार्थः विषयः भवति तद्वदेव घ अ ट अ इयम् आनुपूर्वी अपि विषयः भवत्येव। किन्तु भवद्भिः अधुना घटत्वावच्छिन्नार्थे भिन्ना शक्तिः, आनुपूर्व्यां भिन्ना शक्तिः इति प्रतिपादितं। तर्हि अधुना भिन्न भिन्न शक्तियोः सत्वात् सकृदुच्चरितेन घट शब्देन उभयोः अर्थयोः घटत्वावच्छिन्नार्थस्य आनुपूर्व्यर्थस्य च भानं न स्यात्। तथा च हरिकारिका विरोधः। एवमेव प्रकृतस्थले अशब्दस्य अरूपे अर्थे भिन्ना शक्तिः, आनुपूर्व्याञ्च भिन्ना शक्तिः यदि उच्यते तर्हि अ इत्यस्मात् शब्दात् जायमाने ज्ञाने उभयोः अरूपार्थस्य अत्वरूपानुपूर्व्याश्च विषयतया भानं न स्यात्। एवञ्च न स्वस्ति प्रत्ययो लोके यः शब्दानुगमादृते अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते इति हरिकारिका विरोधात् वैयाकरण सिद्धान्तः भज्येत। इति चेत् अत्र सिद्धान्तिभिः वर्णात्कारः इत्यस्य निष्कृष्टः परिष्कृतः निर्दिष्टः अर्थः वदति। वर्ण विशिष्टात्कार प्रत्ययः वैशिष्ट्यञ्च स्वाद्यवयवकत्व स्ववृत्ति श्रावण प्रत्यक्ष विषयतावच्छेदक वर्णत्व व्याप्य जात्यवच्छिन्न बोधकत्वेन तात्पर्य विषयत्व स्वविशिष्टा घटितत्व एतत् तृतीय संबंधेन।
तृतीय संबंध घटक शक्ति वैशिष्ट्यंच स्वेतरत्व स्वसमभिव्याहृत अकारेतरत्व इत्युभय संबंधेन। पुनः एकवारं वदामि, भवन्तः सम्यक्तया शृण्वन्तु एवञ्च लिखित्वा स्वः श्रावयन्तु च। वर्ण विशिष्टात् कार प्रत्ययः वैशिष्ट्यंच स्वाद्यवयवकत्व स्ववृत्ति श्रावण प्रत्यक्ष विषयतावच्छेदक वर्णत्व व्याप्य जात्यवच्छिन्न बोधकत्वेन तात्पर्य विषयत्व स्वविशिष्टा घटितत्व एतत् तृतीय संबंधेन। तृतीय संबंध घटक वैशिष्ट्यंच स्वेतरत्व स्वसमभिव्याहृताकारेतरत्व इत्युभय संबंधेन। अयं परिष्कृतः अर्थः वर्तते। अमुम् अर्थं कंठस्थीकृत्य भवन्तः श्वः श्रावयन्तु। अधुना कालः जातः, अस्य अर्थस्य समन्वयम् एवञ्च अग्रे शेखर ग्रन्थे यः विचारः वर्तते तद्विचारं श्वः वक्ष्यामि। इदानीं कालः जातः, अतः अत्रैव पाठं समापयामि, स्थापयामि च। छात्राणां प्रश्नाः वर्तन्ते चेत् कृपया वदन्तु। गुरुजी प्रणवः। यद् लिखितः द्वय स्वीकारे हरिकारिकया सह कः विरोधः, पुनः एकवारं कृपया बोधयन्तु। यत्र वृत्तिद्वयं भवति, शक्तिद्वयं भवति, तत्र सकृदुच्चरितेन शब्देन कस्यचित् एकस्यैव अर्थस्य बोधः भवति। उभयोः अर्थयोः बोधः न भवति। यथा पश्यन्तु, हरिशब्दः वर्तते। हरिशब्दः नानार्थकः। तत्र हरित्वावच्छिन्नार्थ निरूपिता शक्ति, विष्णुत्वावच्छिन्नार्थ निरूपिता शक्ति, कपित्वावच्छिन्नार्थ निरूपिता शक्ति हरिशब्दे वर्तते। तर्हि हरिं पूजय इत्यत्र हरिशब्दः सकृदुच्चरितः। सकृदुच्चरितेन हरिशब्देन कस्यचित् एकस्य अर्थस्य बोधः भवति वा हरिशब्दस्य यावन्तः अर्थाः वर्तन्ते तेषां सर्वेषां बोधः भवति? कस्यचित् एकस्यैव भवति। एवं महोदय? आमां श्रूयते महोदय। तर्हि अत्र अशब्दस्य यदि अरूपे अर्थे अत्वरूपायाम् आनुपूर्व्यां च भिन्ना शक्तिः स्यात् तर्हि कदाचित् आनुपूर्व्याः कदाचित् अरूपार्थस्य च बोधः स्यात्। सकृदुच्चरितेन अर्थशब्देन उभयोः अरूपार्थस्य आनुपूर्व्यार्थस्य च बोधः एककालमुच्यतेन सकृदुच्चरितशब्दः सकृदेव अर्थं गमयति, न तु वारं। अत्र सकृत् इति अर्थे विशेषणं सकृत् अर्थविषयकबोधं जनयति। तथा च प्रत्ययो लोके यः शब्दः गमादृते अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते इति हरिकारिकया सह विरोधः। यतोहि हरिकारिकायाः तात्पर्यं वर्तते लोके एतादृशं किमपि ज्ञानं वर्तते। तर्हि लोके कीदृशं ज्ञानं? सविकल्पकज्ञानं। तर्हि सविकल्पकज्ञाने सर्वदा अर्थेन सह आनुपूर्वी अपि भासते। अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते। आनुपूर्वी अपि तस्मिन् ज्ञाने अनुविद्धा भवति। अतः अर्थेन सह सविकल्पकज्ञाने आनुपूर्वी अपि भासते इति वैयाकरणानां सिद्धान्तः। इदानीं भिन्नभिन्ना शक्तिस्वीकारपक्षे तु आनुपूर्व्याः भानं स्यात् अथवा अर्थस्य भानं स्यात्। उभयोः एककालपक्षेन एकस्मिन् ज्ञाने विषयतया भानं न स्यात् इति कृत्वा हरिकारिका विरोधः। एवम् आचार्य, स्पष्टं। धन्यवादः।
अन्येषां प्रश्नाः? गुरुजी, हाँ, एक साथ दो अर्थों लेने से समस्या हो रही थी, इसलिए कहा कि जैसे हरि शब्द एक ही समय में एक ही अर्थों को वाचक होगा, सभी एक को एक साथ नहीं होगा, इसको हाँ। कहकर समाधान दिया है। लेकिन इसी तरह तत्शब्द में भी तत्शब्द एक काल में एक ही शब्द को बोधित करता है, ऐसा मान लेने से तत्शब्द से भी कार्य हो जाएगा। तत्शब्द एक कालावच्छेदेन एक ही शब्द का एक ही अर्थ का बोधक होता है, सही है। लेकिन हरि शब्द और तत्शब्द में एक अंतर है। हरि शब्द नानार्थक है, लेकिन तत्शब्द नानार्थक नहीं है। तत्शब्द नाना अर्थ का बोध यद्यपि कराता है, तथापि तत्शब्द नानार्थक नहीं है। क्यों? क्योंकि तत्शब्द की बुद्धिसत्वोपलक्षित तत्धर्मावच्छिन्न में शक्ति स्वीकार की गई है। यहाँ बुद्धिसत्व जो है वो उपलक्षण होता है, अतः तत्शब्द की बुद्धिसत्वोपलक्षित तत्धर्मावच्छिन्न में शक्ति स्वीकार करने के कारण तत्शब्द नानार्थक नहीं है। इसलिए भूषण सार में आप पढ़े होंगे कि धातु की तदादि जो धातु है उसकी नानार्थकता आपत्ति का वारण तदादि न्याय ने किया है ना। हाँ हाँ, तो तदादि न्याय ने किया माने तत्शब्द अनेकार्थक होते हुए भी तत्शब्द नानार्थक नहीं है। तत्शब्द अनेक अर्थ का बोध कराता है यद्यपि, तथापि वो नानार्थक नहीं है। क्योंकि नानार्थकत्व नाम अनानुगत नाना धर्मावच्छिन्न शक्ति निरूपक धर्मवत्वम्। अनानुगत नाना धर्मावच्छिन्न शक्ति निरूपकतावच्छेदक धर्मवत्वम् नानार्थकत्व। तो तत्शब्द में अनुगत धर्म है, बुद्धिस्थत्व जो है वह एक सभी धर्मों का जितने शक्यतावच्छेदक हैं, इन सारे शक्यतावच्छेदक का अनुगमक बुद्धिस्थत्व है। इसलिए अनानुगत नाना धर्मावच्छिन्न शक्ति निरूपकतावच्छेदक धर्मवत्व तत्शब्द में नहीं आता, इसलिए तत्शब्द नानार्थक नहीं होता। हरि शब्द में कपित्व, हरित्व, विष्णुत्व, इंद्रत्व, अश्वत्व जो नाना धर्म है, उनका अनुगमक कोई एक धर्म नहीं है। इसलिए अनानुगत नाना धर्मावच्छिन्न शक्ति निरूपकतावच्छेदकैक धर्मवत्व हरि शब्द में है। इसलिए हरि शब्द नानार्थक होता है। अनेक अर्थ के बोधक दोनों हैं, हरि शब्द भी है लेकिन तत्शब्द भी है, लेकिन दोनों में अंतर क्या है? हरि शब्द नानार्थक है लेकिन तत्शब्द नानार्थक नहीं है। समझे? हाँ हाँ गुरुजी, ठीक है। समापयामि। नत्वा फणीशं नागेशस्तनुते अर्थ प्रकाशकं मनोरमो मार्थदेहं शब्देन्दुशेखरं। श्री गुरुभ्यो नमः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमामि।